ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಭಾನುವಾರದ ಈ ದಿನ ನಾವು ಭಾನುದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಕೇಳುದ್ರಿಂದ ಆಯುಷ್ಯ ವರ್ಧನೆ ಆಗ್ತದೆ ಪ್ರಜ್ಞೆ ವರ್ಧನೆ ಆಗ್ತದೆ ಮನೋಬಲ ಹೆಚ್ಚಾಗ್ತದೆ ಮತ್ತು ಆಧ್ಯಾತ್ಮಿಕ ಹಾಗೂ ಶಾರೀರಿಕ ತೇಜಸ್ಸು ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಮಂತ್ರ ಕೇಳುವ ಮುಂಚೆ ಭಾನುವಂದ್ರೆ ಏನು ಅಂತ ಭಾನು ಅಂದರೆ ಸುಂದರವಾಗಿರುವುದು ಅಂತ ಅರ್ಥ ಭಾನುಪದದ ಇನ್ನೊಂದು ಅರ್ಥ ಏನಂದ್ರೆ ರಾಜ ಅಂತ ಸೂರ್ಯದೇವರು ಗ್ರಹಗಳಿಗೆ ರಾಜ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಈ ಸಂಕಷ್ಟ ಹರ ಚತುರ್ಥಿಯ ಹೆಸರೇನು ಅಂತ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ ವಿಘ್ನರಾಜ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಗಣಪತಿ ರಾವ್ ಗಣಪತಿಯವರೇ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿನಿತ್ಯ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವಾ ಭಾನು ಅಂದರೆ ಸೂರ್ಯದೇವರು ಭಾನು ಎಂದರೇನು ಎ ನಕ್ಷತ್ರ ಬಿ ಚಂದ್ರ ಸಿ ಆಕಾಶ ಡಿ ಗ್ರಹ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಭಾನುಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಸೂರ್ಯಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನ ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ಆದಿತ್ಯಸ್ಯ ನಮಸ್ಕಾರ ನೇ ಕುರ್ವಂತಿ ದಿನೇ ದಿನೇ ಆಯು ಪ್ರಜ್ಞಾ ಬಲಂ ವೀರ್ಯಂ ತೇಜಸ್ ತೇಷಾಂ ಚ ಜಾಯತೆ ಆದಿತ್ಯಸ್ಯ ನಮಸ್ಕಾರ ನೇ ಕುರ್ವಂತಿ ದಿನೇ ದಿನೇ ಆಯು ಪ್ರಜ್ಞಾ ಬಲಂ ವೀರ್ಯಂ ತೇಜಸ್ ತೇಷಾಂ ಚ आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलम् वीर्यं तेजस्तेषाम् च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलम् वीर्यं तेजस्तेषाम् च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलम् वीर्यं तेजस्तेषाम् च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारा कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्काराण्ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलम् वीर्यं तेजस्तेषाम् च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलम् वीर्यं तेजस्तेषाम् च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्काराणिकुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान्ेकुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने, उन्दा दिने।, प्र दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलम् वीर्यं तेजस्तेषाम् च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलम् वीर्यं तेजस्तेषाम् च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्काराणि कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्काराणिकुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते आदित्यस्य कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषाम् च जायते